विश्वनारायणं देवमक्षरं परमं पदं विश्वतःपरमा नित्यं विश्वनारायणं भजं विश्वमेवेदं पुरुषस्तद्विश्वोपदेवते पदं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं पराजरं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते वा अन्तर्बहिस्तत् सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं समुद्रयन्तं विश्वशम्भवं पद्मघोषप्रदेगाशिवं हृदयं चाप्यथोमुखम् अथो निश्यामिरस्यां देनाभ्यामुपरितिष्ठते ज्वालमानाकुलं भाले विश्वस्यायतनं महत् सन्दरगं जनाभिष्करं भत्यागोचरन्यभं तस्यां देशुरं सूक्ष्मिन्दस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानित्यर्विश्वाच्चर्विश्वकामकः चोग्रभिग्रभजं निष्ठन्नाराहमजनः कविः तीर्थगोद्भमदिशाये रश्मयस्तस्य सन्ददा सन्दावेदस्वं देहमापादुतमस्तकः तस्य मध्ये वन्यजिघा नियोद्भाव्यवस्थितः नीलनो इदमध्यस्तात् विद्युल्लेगे उपास्वरा नीवालोकवन्तं मे पीताभा सत्यनोपमा तस्य शिखायां मध्ये ब्रह्मा आत्मा व्यवस्थितः ब्रह्मस्वोक्षरः परमस्वराज राजाधिराजाय प्रदक्यदाहिने नमो वयं वैश्वराय कुर्महे समेगामाय मह्यं कामेश्वरो वैश्वमनोददातो कुबेराय वैश्वराय महाराजाय नमः भो ॐ तद्ब्रह्मा भो ॐ तद्वायुः भो ॐ तदात्मा भो ॐ तत्सत्यं भो ॐ तत्सर्वं भो ॐ तत्पुरो नमः अन्तश्चरति भूते जुहायां विश्वभूतिषु त्वमेत्यस्त्वं यज्ञारस्त्वमिन्द्रस्त्वगोरुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदाभोज्यो देवसोऽमृतं ब्रह्मभूर्भुवस्व ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मा शिवो मे अस्तु सदा